स्कारान अवाप्नु युः इति कृत्वा मया कथामाध्यमेन एते ये राजकुमारः सन्ति तान् बोधयितुम् अहं कथाः कथयामि। तत्र पशूनां कथा, मृगाणां कथा, सतत् सिंहानां कथा, तत्सर्वं भवन्तः जानन्ति। अतएव कथा छलेन, कथा व्याजेन यः संस्कारः भवति, नवे भाजने लग्नः संस्कारः नान्यथा न भवति। अतएव बालाः यदि कथा शृण्वन्ति चेत् ते तेषां संस्काराः सुदृढाः दृढतराः च भवन्ति इति। अपि च संस्कृतसाहित्यस्य, संस्कृतवाङ्मयस्य कथा जातं सर्वं वेदेषु अपि सन्ति, वेदेषु अपि अस्ति। अपि च उत्तरवर्ती साहित्येपि यथा अस्माभिः सर्वं साम्प्रतम् अन्तर्जाले लब्धुं शक्यते। अपि च प्रिंट मीडिया इत्यत्रापि हार्ड कॉपी इत्य सर्वं लब्धुं शक्यते। तेषु केवलं केषाञ्चन ग्रन्थानाम् अहं नामोल्लेखं करोमि, यथा पञ्चतन्त्रम्। पञ्चतन्त्रस्य कथा अतीव प्रसिद्धा, विश्वस्मिन् सर्वास्वपि प्रायेण भाषासु पञ्चतन्त्रस्य भाषान्तरणं जातम् इति भवन्तः जानन्ति। अपि च हितोपदेशः अपरः ग्रन्थ तुल्यः ग्रन्थः एव इति वक्तुं शक्यते। अपि च बृहत्कथा पैशाची भाषायां निबद्धं प्राचीनं गद्य साहित्यम् इति वक्तुं शक्यते। अपि च सद्यः एव पोलसि महोदयेन अत्र वर्णनं कृतं वेतालपञ्चविंशति इति वेतालकथा, तस्य अत्र दूरदर्शने अपि वेतालपञ्चविंशति धारावाहिककार्यक्रमः प्रसारितः आसीत्, भवद्भिः स्मर्यते चेत् भवन्तः जानन्ति। अपि च शुकसप्तति इति, शुकसप्तति शुकः पेरट्, शुकः पक्षी, तेन सप्ततिकथाः कथ्यन्ति इति शुकसप्ततिः इति वक्तुं शक्यते। अपि च सिंहासन द्वात्रिंशिका, सिंहासन बत्तीस इति हिन्दीभाषायां तु प्रसिद्धं, तद्विषयेपि तत्र कार्यक्रमः, धारावाहिकः कार्यक्रमः दूरदर्शनेन प्रसारितः आसीत् बहुकालपूर्वम्। अपि च गुणाढ्यस्य बृहत्कथा इति मया उक्तमेव, किञ्चित् अन्यत् अपि अहं वदामि। वेतालपञ्चविंशति इति उक्तं, शुकसप्तति इति उक्तम्। अपि च तत्र संस्कृतसाहित्ये कथासाहित्य विशेषतः पञ्चतन्त्रं विश्वसाहित्ये भारतस्य अमूल्यं रिक्थम् इति वक्तुं शक्यते, अतीव लोकप्रियत्वं भजते पञ्चतन्त्रम् इति। अमरचित्रकथामाध्यमेन बालाः तत् सर्वासु भारतीयभाषासु अपि पठन्ति इति वक्तुं शक्यते। अत एव गद्यसाहित्यं, कथासाहित्यम् अतीव अमूल्यम्, अतीव प्रसिद्धम्, अतीव सरलम्, अपि च प्रेरकम् अस्ति। एतत् सर्वम् ऐतिह्यं, परं साम्प्रतम् अस्माकं ये आधुनिकाः लेखकाः, कवयः, रचनाकाराः यथा विश्वासमहोदयः, तादृशाः सर्वे संस्कृतज्ञाः कथासाहित्यं, साहित्यस्य निर्माणं कुर्वन्ति, विभिन्नासु पत्रपत्रिकासु तत्सर्वं प्रकाश्यते, अपि च सञ्चारमाध्यमेषु अपि तत् सर्वम् अस्माभिः लब्धुं शक्यते। अतीव संस्कृतस्य कथासाहित्यम् अतितरां लाभप्रदम्, उपदेशप्रदं, संस्कारप्रदायकम्, अपि च जीवने यत्किमपि भारतीय प्राचीनसाहित्यं, सनातनसाहित्यं, वैदिकसाहित्यं वा अस्ति, यत्र मानवजीवनस्य मूल्यमस्ति, यत् पूर्णता केन प्रकारेण प्राप्येत, अस्माकं स्वरूपं किं, सच्चिदानन्दस्वरूपम् अस्माकं, यथा भगवत्पादैः, भाष्यकारैः, शङ्कराचार्यैः वयं बोधिताः तद्वत् अस्माकं शिवोऽहं शिवोऽहं शिवोऽहम् इति स्वरूपम् अस्माकं। तत् बोधने कथासाहित्यं केन प्रकारेण सहायकं भवति, तत्सर्वं विश्वासमहोदया कथयिष्यन्ति। अन्ये च द्विदिवसीयाम् अस्यां सङ्गोष्ठ्यां ये शोधार्थिनः विद्वांसत्वे स्वीय शोधपत्रमाध्यमेन अत्र उपस्थापयिष्यन्ति, अतितराम लाभप्रदायिनी भविष्यति इयं सङ्गोष्ठी। अपि च पलोस् महोदयेन उक्तं यत् एषा व्याख्यानमाला प्रतिवर्षं यथा प्रवर्त्यते, आगामिषु वर्षेषु अपि साक्षात् विद्वांसः तत्र स्थाने सम्प्राप्य अत्र स्वीय स्वीय विचारान्, अनुभवाञ्च संविभाजयिष्यन्ति इति मन्ये। एतत् सर्वम् उक्त्वा अहम् एतदपि वक्तुं शक्नोमि यत् भारतः विशालः देशः, अनेकानि राज्यानि, परं केरलं तेषु सर्वेषु राज्येषु
अहम मन्ये अतितराम समृद्धम साहित्येपि कला विषयेपि संगीत विषयेपि अस्माकं वैदिक परंपरासोपि केरलं वैशिष्ट्यं विशिष्टतां भजते इति। अतएव केरले राज्ये अस्मिन् स्थाने एतादृशी संगोष्ठी नूनं सर्वेषां कृते लाभप्रदायिनी भविष्यति। अस्याः संगोष्ठ्याः उद्घाटनं कृत्वा अहं स्वयं सौभाग्यं स्वीकरोमि अनुभवामि च। धन्यवादाः। जयतु भारतं, जयतु संस्कृतं। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। धन्यवादाः। धन्यवादाः श्रीमन्। महान् सन्तोषः अस्माकं भवतां शब्दश्रवणेन। अग्रिम कार्यक्रमः अस्ति मुख्यभाषणं, परीक्षित स्मारक प्रभाषणम् इति उच्यते। कथासाहित्यं संस्कृतवाङ्मये इति विषयम् अधिकृत्य अस्माकं पुरतः प्रभाषणार्थं समुपस्थितः अस्ति डाक्टर् एच्.आर्. विश्वास् महोदयः। विश्वास् महोदयस्य परिचयनार्थम् अत्र निमिषद्वयं वयं स्लैड् पठामः। किरण् जी, स्लैड् प्रदर्श। इदानीं विश्वास् महोदयं प्रार्थये स्वकीय भाषणेन अस्मान् तोषयन्तु इति। श्रूयते किम् ईश्वर? आम् महोदय। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। परमादरणीय पौलस् महोदय, गुरुवर्य महामहोपाध्याय गंगाधर नायर महोदय, मित्रवर्य बलदेवानंद सागर महोदय, अहमपि अद्य ईश्वरादेशं अंगीकृत्य एव अत्र किञ्चित् कथयितुम् उद्युक्तः अस्मि। वस्तुतः मम क्षेत्रम् अन्यदेव, सम्भाषणस्य पाठनं तत्रैव मम कालः गच्छति। तथापि मध्ये मध्ये कदाचित् विदुषां मध्ये मेलितुमपि कश्चन अवसरः लभ्यते। तादृशः एकः विशिष्टः अवसरः मया अद्य प्राप्तः अस्ति। अस्य
महाविद्यालयस्य अस्यां व्याख्यानमालायां मदीयानि अपि कानिचित् वचनकुसुमानि अर्पयितुम् अहं यम् अवसरं प्राप्तवान् अस्मि तदर्थम् अहम् आत्मानं धन्यं मन्ये। एतदर्थं ये अवसरं कल्पितवन्तः तेभ्यः आदावेव अहं कृतज्ञताम् आविष्करोमि। अद्यतनः विषयः अस्ति संस्कृतवाङ्मये कथा कथासाहित्यम् इति विषयः। अहं चिन्तयामि यदि एतद् शीर्षकं परिशील्यते प्रायः संस्कृतवाङ्मयस्य अर्धभागः अथवा अर्थात् अधिकभागः अत्रैव आगच्छति। संस्कृतवाङ्मये अधिकतया यद्यदस्ति तत्सर्वमपि कथा इत्यत्रैव अन्तर्गतं भवति। किमर्थम् इति चेत् कथायाः स्वरूपविषये अग्निपुराणे यदुक्तमस्ति बलदेवानन्दसागरवर्येण तस्य सम्यक् वर्णनं कृतमेव अस्ति। अमरकोशकारः वदति प्रबन्धकल्पनाकथा इति। भरतः वदति प्रबन्धस्य कल्पनारचना बहु अनृता स्तोकसत्या। बहूनां कथनम् एतादृशमेव अस्ति। प्रबन्धकल्पनां स्तोकसत्यां प्राज्ञाः कथां विदुः इत्यपि तस्य अन्यत् लक्षणमस्ति। एतस्य सर्वस्य परिशीलनं कुर्मः चेत् किं ज्ञायते इति चेत् यत्र कल्पनायाः एव आधिक्यम् अस्ति सत्यभागः न्यूनः अस्ति किन्तु कल्पनायामेव आधिक्यम् अस्ति। सा च कल्पना रम्या कल्पना भवेत् अत्यन्तम् आकर्षिका कल्पना भवेत् तादृशी कल्पना यत्र अस्ति तादृशमेव कथासाहित्यम् इति वक्तुं शक्यते। यदि एवम् अङ्गीक्रियते अत एव अहम् उक्तवान् संस्कृतवाङ्मयस्य अर्धादधिकभागः अत्रैव प्रविशति। यद्यपि गद्यं पद्यं चम्पूः इति विभागः अस्ति छन्दोबद्धानि पद्यानि यत्र भवन्ति तादृशं पद्यकाव्यं तदितरत् यत्र पद्यस्य स्पर्शः न भवति तादृशं गद्यं द्वयोरपि मिश्रणं यत्र भवति तत् चम्पूकाव्यम् इति सामान्यः कश्चन विभागः अस्ति अस्त्येव। तथापि पद्यकाव्यानि यानि सन्ति तेषु बहुषु पद्यकाव्येषु अपि एतद् लक्षणं यदस्ति स्तोकसत्या कल्पनाधिक्यम् इति यदुच्यते एतादृशं तत्रापि भवत्येव। तस्मात् कारणात् वयं बहून् अंशान् अत्रैव कथासाहित्यम् इत्यत्रैव अन्तर्भावयितुं शक्नुमः। भवतु नाम कथमपि परिगणना यादृशी अपि भवतु आहत्य यत्र कल्पनायाः आधिक्यमस्ति रामणीयकम् अधिकमस्ति तादृशं वयं कथा इति स्वीकर्तुं शक्नुमः।
यथा विदुषा बलदेवानंद सागर महोदयेन इदमिदानी उक्तमस्ति एतादृशं कथा साहित्यं सर्वत्रापि वर्तते। वेद साहित्यं परिशीलयामश्चेत् तत्रापि एतादृशं कथा साहित्यमस्ति। नचिकेतसः कथा स्यात्, सत्यकाम जाबालस्य कथा स्यात्, तादृशाः बहवः विषयः तत्रापि सन्ति। उपनिषत्सु अपि तथैव, पुनः वक्तव्यमेव नास्ति। ततः अग्रे आदिकाव्यं वाल्मीकिरामायणं यदि परिशीलयामः, रामस्य कथा, रावणस्य कथा इत्यादिकं तु तत्र आधिकारिकम् इतिवृत्तम् इति यदस्ति तत्सर्वं तत्र अस्ति अस्त्येव। तेन सह रामायणे अपि एतादृश्यः कथाः कल्पिताः स्युः कदाचित्, अथवा कदाचित् पूर्वं प्रवृत्तम् इत्युक्त्वा यत्किञ्चित् कथ्यते, यस्य च आधारेण नीत्याः बोधनं भवितुमर्हति, तादृश्यः कथाः रामायणे अपि सन्ति। विस्तरं न करोमि, तथापि अरण्यकाण्डे सीतारामलक्ष्मणाः यदा गच्छन्तः भवन्ति तदा सीता राममुद्दिश्य किञ्चित् निवेदनं करोति। आयुधं यदि वयं गृहीत्वा सञ्चरामः, मनुष्यः यदि आयुधं गृहीतवान् भवति तर्हि तस्य मनः हिंसायां प्रवर्तते इति स्मारयितुं सीता तदपि वाक्यम् उक्त्वा स्नेहाच्च बहुमानाच्च स्मारये न तु शिक्षये इति पूर्वम् उक्त्वा एव सा एकां कथां स्मारयति। प्रसिद्धा कथा अस्ति, कश्चन सैनिकः खड्गं किञ्चिदानीय कस्यचित् यतेः सकाशे अर्पयति, न्यासरूपेण रक्षतु इति। किमर्थम् इति चेत् सः तपस्वी, तपः कर्तुम् आरब्धवान्, तस्य तपसः भङ्गः करणीयः इति कृत्वा इन्द्रः एव तथा कृतवान्। सः न्यासरूपेण खड्गम् अर्पयति, सः योगी तपस्वी खड्गं स्वीकरोति, खड्गस्य रक्षणं कर्तुम् इच्छति, तदर्थं सः यत्र यत्र गच्छति सर्वत्र खड्गं नयति। सहजतया हस्ते यः खड्गः अस्ति तस्य प्रयोगं कर्तुं सः इच्छति, सस्यानि कर्तयति, वृक्षान् छिनत्ति, अन्ततो गत्वा सः पशुवधे अपि प्रवृत्तः भवति। तस्य लक्ष्यं यदासीत् तदवगतम् अभवत्। एतत् स्मारयन्ती सीता रामं वदति, इत्युक्ते तस्मिन् अवसरे एतादृशी कथापि काचित् रामायणेपि उक्ता अस्ति। अतः एतादृश्यः कथाः न केवलं रामायणे, महाभारतेपि अनेकाः कथाः सन्ति। अस्माकं परम्परायां वाल्मीकिरामायणं तथैव व्यासभारतम् एतद्वयमपि इतिहासत्वेनापि अङ्गीकृतमस्ति, पुराणत्वेनापि अङ्गीकृतमस्ति। तस्मिन् महाभारते एतादृश्यः अनेकाः कथाः भवन्ति। कौरवाणां पाण्डवानां कथा अस्ति, सा अत्यन्तं प्रसिद्धा अस्ति, किन्तु तत्र मध्ये मध्ये एतावत्यः कथाः सन्ति महाभारते, बहूनाम् अस्माकं
ज्ञानमेव मशानम् विशिष्य अहम् किमर्थम् एतद् वाक्यं वदन् अस्मि इत्युक्ते सामान्यतः वयं संस्कृतज्ञाः अपि रामायणं वा महाभारतं वा पूर्णम् आन्तं परिशीलितवन्तः न भवेम यदा यदावश्यकं तावन्तं भागं केवलं वयं पश्येम सत्यमपि अस्माकं विद्यालयसम्बद्धं किञ्चित् पाठनं करणीयं तथा अस्ति चेत् तस्मिन् प्रसङ्गे यदावश्यकं तद् केवलं पश्यामः किन्तु किमपि व्याजं कल्पयित्वा वा एतादृशं महाकाव्यं पूर्णतः अस्माभिः पठनीयम् अहं किमर्थम् एतद् वाक्यं वदन् अस्मि इत्युक्ते केनचित् कारणेन एषु दिनेषु महाभारतस्य पूर्णं परिशीलनं मया करणीयम् अभवत् तेन केनचित् कारणेन तदा मम एतावान् विस्मयः जातः महाभारते एतादृश्यः अपि कथाः सन्ति प्रायः 30-40 अधिकवर्षेभ्यः संस्कृतकार्यमेव कृतवतः संस्कृतक्षेत्रे स्थितवतः मया ममापि आश्चर्यमभवत् महाभारते एतादृश्यः कथाः सन्ति अस्माकं देशस्य सुप्रसिद्धा संस्कृतदैनिकपत्रिका सुधर्मा अस्ति तस्याः सम्पादकाः मां प्रार्थितवन्तः आसन् एषु दिनेषु किञ्चित् लिखित्वा ददातु इति तदर्थमहम् एतम् अनुभवं स्वीकृत्य महाभारतान्तर्गताः काश्चन उपकथाः इति सप्ताहे एकाम् उपकथां विलिख्य दातुम् अङ्गीकृतवान् तदर्थं यदा परिशीलनं कुर्वन् आसम् मम एतावत् आश्चर्यं सञ्जातम् अनन्तरकाले वयं पञ्चतन्त्रे हितोपदेशे वा यादृश्यः कथाः पश्यामः तादृश्यः कथाः अपि महाभारते सन्ति समानाः कथाः काश्चन काश्चन ततोपि विचित्रतराः कथाः महाभारते अपि सन्ति पञ्चतन्त्रे त्रयाणां मीनानां कथा अत्यन्तं प्रसिद्धा अस्ति अनागत विधाता च प्रत्युत्पन्न मतिश्चयः द्वावेव सुखमेदेहते यद्भविष्यो विनश्यति इति अन्ते यत् सुभाषितमस्ति तत्सम्बन्धे या कथा अस्ति सापि कथा महाभारते एव अस्ति महाभारतात् एव सा कथा उद्धृता इति वक्तुं शक्यते किञ्चित् भिन्नप्रकारेण यद्भविष्यः इति नाम नास्ति दीर्घसूत्री इति नाम अस्ति किन्तु कथायाः तात्पर्यं तु एतदेव पुनः अस्माकं प्राचीनानां कल्पना एव एषा यत्किञ्चित् कथ्यते चेत् तस्य अस्माकं कथनं तदस्माकं कथनं रोचकं भवेत् आकर्षकं भवेत् अतः तादृशं कथनं कुर्वन्ति अतः यद्वक्तव्यमस्ति तत्सर्वमपि कथामुखेन कथयन्ति महाभारते ज्वरः कथम् उत्पन्नः अस्ति ज्वरोत्पत्तिकथा अपि महाभारते अस्ति तथैव वयं प्रतिदिनं पादरक्षायाः उपयोगं कुर्मः वर्षाकाले छत्रस्य उपयोगं कुर्मः पादरक्षायाः उत्पत्तिः कथम् अभवत् छत्रस्य उत्पत्तिः कथम् अभवत् आरम्भे एतादृश्यः कथाः अपि महाभारते सन्ति मम कथनस्य तात्पर्यम् एतदस्ति वाल्मीकिः स्यात्
व्यासः स्यात् अथवा अनन्तरं ये आगतवन्तः कवयः स्युः ते सर्वेपि यत्किञ्चित् कथ्यते चेत् तद् अत्यन्त रोचकरूपेण कथनीयम् आकर्षकरूपेण कथनीयम् तदर्थं केवलम् उपदेशम् अकृत्वा एतेन माध्यमेन कथादि माध्यमेन कथनम् आरब्धवन्तः तस्मात् कारणादेव कथा साहित्यम् इति यदस्ति एतद् महता प्रमाणेन वर्धिष्णु अभवत् वर्धितम् अभवत् रामायणस्य विषये किञ्चिदुक्तं मया महाभारतविषयेपि किञ्चिदुक्तं मया अग्रे भगवता व्यासेन यानि अष्टादश पुराणानि विरचितानि सन्ति मद्वयं भद्वयं चैव ब्रत्रयं वचतुष्टयं अनापलिंग कूस्कानि पुराणानि प्रचक्षते इति यानि पुराणानि सन्ति अष्टादश पुराणानि तेष्वपि एतादृश्यः कथाः अतीव रोचिकाः कथाः असंख्याः कथाः दृश्यन्ते केवलं एकां कथां स्मरयितुम् इच्छामि अहं यथा उक्तवान् सद्यः काले पद्मपुराणस्य परिशीलनं करणीयम् आपतितं मया मम विस्मयस्य पारः एव नासीत् पद्मपुराणेपि एतादृश्यः कथाः सन्ति द्वित्रैः वाक्यैः एकां कथां स्मारयितुम् इच्छामि सरस्वतीनद्याः तीरे सिद्धाश्रमः नाम कश्चन आश्रमः आसीत् ग्रामः तत्र कपिलनामकः कश्चन विप्रः आसीत् सः विष्णुभक्तः लक्ष्मीनारायणपूजां प्रतिदिनं करोति तस्य विप्रस्य गृहे कश्चन बिडालः आसीत् बिडालः आहाररूपेण मूषिकं खादति वयं जानीमः एव विप्रः रात्रौ दीपं ज्वालयित्वा भगवतः पूजां करोति तदा मूषिकः अपि आगत्य पार्श्वे उपविशति स्म किमर्थमिति चेत् तस्य दीपस्य तैलं यदा समाप्तं भवति तदा तां वर्तिकां भक्षयितुं मूषिकाः आगच्छन्ति तान् मूषिकान् खादितुं शक्नोमि इति कृत्वा बिडालः तत्र उपविशति स्म एकस्मिन् दिने एकादशी दिनमासीत् विप्रः पूजां कर्तुम् उद्युक्तः पूजां कुर्वन्नासीत् किन्तु सः कदाचित् किञ्चित् श्रान्तः अभवत् तत्रैव तस्य तन्द्रा आगता विप्रस्य पार्श्वे बिडालः उपविष्टः आसीत् तस्मिन् समये एका मूषिका तत्र आगतवती मूषिका आगत्य पश्यति दीपः ज्वलन् अस्ति किन्तु दीपे तैलं समाप्तप्रायं किञ्चिदस्ति सा मूषिका तस्य दीपस्तम्भस्य उपरि आरोहणं करोति उपरि यदा आरोहणं करोति तदा सा पुरतः बिडालं पश्यति तस्याः भयम् अभवत् भीत्या ततः पलायति तदा किम् अभवत् वर्तिका या अस्ति सा वर्तिका मूषिकायाः पादस्पर्शकारणतः किञ्चित् अग्रे नुत्ता अभवत् दीपः सम्यक् अज्वलत् सा मूषिका गता बिडालेन सा गृहीता नाभवत् तदनन्तरकाले केषाञ्चित् वर्षाणाम् अनन्तरं सा विप्रः दिवङ्गतः विष्णुलोकं गतवान् मूषिकः अपि विष्णुलोकं गतवान् तदनन्तरं सः मूषिकः भूलोके जन्म प्राप्तवान् एकादशी दिने यदा विप्रः पूजादिकं कुर्वन् आसीत् तदा भगवतः पुरतः उपविष्टः आसीत् सः बिडालः इति कारणतः
तस्य पुण्यस्य प्रभावेण सः राजा भूत्वा जन्म प्राप्तवान् अन्यस्मिन् जन्मनि जन्म प्राप्तवान् अस्ति युवा जातः तस्य विवाहः जातः योग्या कन्यका लब्धा महाराज्ञी अस्ति पुनः कस्मिंश्चित् पुण्यतिथौ तस्य महाराजस्य मनसि विष्णोः पूजा करणीया इति इच्छा भवति तदा सः पत्नीमपि स्वीकृत्य मन्दिरं गच्छति मन्दिरं गत्वा पूजादिकं करोति तत्र भित्तौ सः एकस्य बिडालस्य चित्रं पश्यति पार्श्वे राज्ञी अस्ति यदा सः बिडालस्य चित्रं पश्यति तस्य हासः आगच्छति राज्ञ्याः मुखं दृष्ट्वा सः हसति राज्ञी पृष्टवती किमर्थं हसति इति तदा सः उत्तरं वदति पूर्वजन्मनः स्मरणम् अभवत् अहं पूर्वजन्मनि कश्चन बिडालः आसम् विप्रस्य गृहे पूजासमये अहं तथा उपविष्टवान् आसम् तस्य पुण्यस्य कारणतः अहम् अस्मिन् जन्मनि राजा अस्मि तद् श्रुत्वा राज्ञी वदति अहं पूर्वतनजन्मनि सा मूषिका आसम् या मूषिका दीपस्य ज्वालाम् अधिकां कृतवती सा मूषिका अहमेव अस्मि मया तत् पुण्यकार्यं कृतम् किं पुण्यकार्यं कृतम् इति चेत् दीपः अधिककालं प्रकाशमानः यथा भवेत् तथा मया प्रयत्नः यः कृतः आसीत् तस्य पुण्यस्य कारणेन अहमिदानीं महाराज्ञी जाता अस्मि एतादृशी अत्यन्तं विशिष्टा अपि काचित् कथा पद्मपुराणे अस्ति मम कथनस्य तात्पर्यम् एतदस्ति सामान्यान् जनान् उद्दिश्य भवन्तः भगवतः पूजां कुर्वन्तु देवस्य सेवनं कुर्वन्तु इति कथयन्ति चेत् तावता तत्र महती रुचिः न भवति किन्तु तत्रापि कथामाध्यमेन कथां योजयित्वा यतः एतत् कार्यं बिडालेन कृतं तदर्थं सः महाराजः अभवत् मूषिकया एतत् कार्यं कृतं तस्मात् कारणात् सः महाराज्ञी अभवत् एवं कथ्यते चेत् तस्य प्रभावः अधिकः भवति अस्मत् प्राचीनाः एतं विषयं सम्यक् जानन्ति स्म अतः यद्यद् उच्यते तत्सर्वं कथामाध्यमेन कथनीयं तस्य प्रभावः अधिकः अतः एव परम्परायां कथानां स्थानम् अधिकम् अधिकं जातमस्ति ततः अग्रे आगच्छामः मित्रवर्येण मया यानि यानि नामानि वक्तव्यानि इति चिन्तनं कृतमासीत् तानि सर्वाणि नामानि उक्तानि एव यथा गुणाढ्यस्य बृहत् कथा अस्ति सोमदेवस्य कथासरित् सागरः अस्ति क्षेमेन्द्रस्य बृहत् कथामञ्जरी अस्ति एतादृशं कथासाहित्यम् अस्माकं देशे अस्ति इति एतदस्माकम् एकं भाग्यं सौभाग्यं वस्तुतः किन्तु दौर्भाग्यवशात् येषु दिनेषु किं जायमानमस्ति इत्युक्ते अस्माकं गृहेषु कथां कथयितुं ज्येष्ठानामपि समयः अपि नास्ति आसक्तिरपि नास्ति अतः कथा कथन परम्परा एव नष्टा जायमाना अस्ति एतद् विषयेपि अस्माभिः अवश्यं चिन्तनीयमस्ति कियद् आकर्षकं भवति कथाविषयः वक्तव्यः भवति तत्र व्याकरणसम्बद्धान् अंशानपि योजयन्ति अस्माकं पूर्वजाः यथा बृहत् कथा सम्बन्धे काचित् कथा अस्ति सातवाहन महाराजः आसीत् सातवाहन अत्यन्तं प्रसिद्धः सः कदाचित् अन्तःपुरस्य राज्ञीभिः सह जलक्रीडां कर्तुं गतवान्
यदा सः राज्ञीभिः सह नद्यां वा जलक्रीडां कुर्वन् आसीत् तदा तस्य पत्नी तं वदति भोः राजन् मोदकैस्ताडय इति वदति। राजा चिन्तयति सः संस्कृतम् अधिकं न जानाति स्म, सः चिन्तितवान् एषा किं वदति मोदकैः ताडय, मोदकं खाद्यविशेषः अस्ति, तादृश मोदकैः ताडय इति वदन्ती अस्ति। कदाचित् अस्याः राज्ञ्याः एतादृशः अपि कश्चन दोहदः अपि भवितुमर्हति, गर्भिण्यवस्थायाः विचित्राः अपेक्षाः भवन्ति इति कथयन्ति दोहदशब्देन। मृत्तिका भक्षणीया इति इच्छा भवति कस्याश्चित्, तद्वदेव मोदकैः ताडनं प्राप्तव्यम् इति इच्छा जाता स्यात् इति मत्वा सः राजभवनम् आगत्य पाचकम् उक्त्वा मोदकान् निर्माय मोदकैः ताडयति। तदा सः उच्चैः हसति, मया तथा उक्तं नासीत्, मा उदकैः ताडय, जलेन मां न प्रहरतु इत्युक्तम् आसीत् इति। सातवाहनस्य अत्यन्तम् अवमाननं भवति, छे मया संस्कृतम् एतावदपि न ज्ञातं खलु, झटिति मया संस्कृतस्य अध्ययनं करणीयम्। किन्तु संस्कृताध्ययनं न तथा सुकरम्, द्वादशभिः व्याकरणम् इति श्रूयते, व्याकरणस्य अध्ययनं कर्तुं द्वादशवर्षाणि आवश्यकानि, अतः दीर्घकालपर्यन्तं करणीयं खलु, किं करोमि। सः मन्त्रिणः आहूय पृच्छति अल्पेन कालेन मां संस्कृतं पाठयितुं शक्नुवन्ति वा इति। गुणाढ्यः एवमेव वदति द्वादशवर्षाणि अपेक्षिता। शर्ववर्मा इति कश्चन मन्त्री वदति न, षड्भिः मासैः अहं पाठयितुं शक्नोमि। तदा सः वदति षड्भिः मासैः यदि पाठयितुं भवान् शक्नोति, अहं मया याः भाषाः ज्ञाताः भवन्ति एताः भाषाः परित्यजामि इति गुणाढ्यः सङ्कल्पं करोति। शर्मवर्मा अनन्तरं भगवतः अनुग्रहेण कातन्त्रव्याकरणम् इति किञ्चित् व्याकरणं प्राप्य अल्पेन कालेन महाराजं संस्कृतज्ञं कृतवान् सातवाहनम्। किन्तु गुणाढ्यः यः अस्ति सः एतेन विषण्णः जातः, तावता सः बृहत्कथां लिखितवान् आसीत्। बृहत्कथा पैशाची भाषायां या अस्ति बृहत्कथा, बृहत्कथां लिखितवान् आसीत्। सः विषादम् अनुभूतवान्, अरण्यं गत्वा एकत्र उपविष्टवान्, क्रमशः बृहत्कथायां यद् लिखितमस्ति एकैकां कथां क्रमशः पठितुम् आरब्धवान्। पठित्वा एकां कथां पठति, अनन्तरं तद् ताडपत्रम् अग्नौ अर्पयति, अनन्तरं सः नाशं करोति। तन्मध्ये कदाचित् सातवाहनः मृगयार्थं गताः, तत्र पश्यति सर्वेपि हरिणाः इदानीम् अत्यन्तं कृशाः जाताः सन्ति, न दृश्यन्ते, दृश्यन्ते चेदपि ते अत्यन्तं हरिणाः, किमर्थम्। सः यदा विचारितवान् ज्ञातम् अभवत् अरण्यमध्ये कुत्रचित् गुणाढ्यः एवं कुर्वन्नस्ति, प्रतिदिनं कथाः पठति, तस्य कथाः श्रोतुम् एते सर्वेपि मृगाः तत्र गच्छन्ति, अतः ते मृगाः इदानीम् आहारसेवनेऽपि व्यस्ताः न सन्ति, तेऽपि तस्मादेव कृशाः जाताः सन्ति इति राजा एतं विषयं जानाति। तदनन्तरं गुणाढ्यः एकैकां कथाम् उक्त्वा सर्वं कथा जातं यदस्ति तत्सर्वम् अग्नौ प्रक्षिपति। तस्मात् कारणादेव गुणाढ्येन रचिता बृहत् कथा या अस्ति सा अद्यापि न उपलभ्यते। ता कथा इतः अस्माकं देशात् विदेशं प्रति गता अभवत्। तदनन्तरं सोमदेवस्य कथा सरित् सागरः इत्यत्र एषा कथा लभ्यते, भवतु नाम। एतत् मया किमर्थम् उक्तम् इति चेत्
अत्र कीदृशः कल्पना विलासः अस्ति त कथा इत्युक्ते कल्पना विलासः किम् एतद् आवश्यकम् एकः प्रश्नः उत्पन्नः केचन कदाचित् पृच्छेयुः कल्पना भवन्तः वदन्ति कल्पना अनेकाः कल्पनाः कुर्वन्ति कल्पनाभिः किं प्रयोजनम् अद्भुता काचित् काल्पनिकी कथा अस्ति वयं कल्पनाः एव स्वीकृत्य किं कुर्मः एताः कल्पनाः किम् अस्माकम् आहारं यच्छन्ति अन्नं यच्छन्ति किम् एतादृशं प्रश्नमपि आधुनिकाः पृच्छेयुः एव अतः अस्माकं तादृशं शिक्षणम् आवश्यकं तादृशः विद्याभ्यासः आवश्यकः यः अस्माकं जीविकां दद्यात् अन्नं दद्यात् धनं दद्यात् तादृशमेव अस्माकम् आवश्यकं कल्पना नावश्यकी इत्यपि केचन वदेयुः किन्तु अस्माकं जीवने कल्पनायाः अपि अत्यन्तं महत्त्वमस्ति साहित्यम् इति यद्यद् सृष्टमस्ति प्रायः सर्वमपि कल्पनायाः कारणात् एव सृष्टमस्ति दौर्भाग्यवशात् अधुनातनकाले यद्यपि वयं वदामः आधुनिकानि संसाधनानि अधिकानि सन्ति तेन अस्माकं सुविधाः अधिकाः जाताः सौकर्यम् अधिकं जातमस्ति सर्वं सत्यम् किन्तु तेन किं जायमानमस्ति इति चेत् अल्पस्माकं कल्पनासामर्थ्यं हीयमानमस्ति एकं सरलम् उदाहरणं वक्तुम् इच्छामि ममापि बाल्यकाले मम मातामही वा कथां वदति स्म श्रीरामः एतादृशः श्रीकृष्णः एतादृशः इति ज्येष्ठानां मुखतः अहं कल्पनां करोमि स्म रामस्य कथां श्रुत्वा रामस्य स्वरूपम् एतादृशं विशिष्टं किञ्चित् रूपम् अहं कल्पयामि स्म तदेव रूपं प्रत्येकं जनः अपि यः यः रामस्य विषये चिन्तनं करोति तस्य मनसि रामस्य अन्यत् किञ्चन रूपं भवति प्रायः पञ्चविंशतिवर्षेभ्यः पूर्वं दूरदर्शने रामायणधारावाहिनी आगता इदानीं पश्यन्तु रामः इत्युक्ते सर्वेषां मनसि तस्यां धारावाहिन्यां यः रामस्य यत् पात्रं कृतवान् आसीत् तदेव चित्रं स्फुरति न ततोऽधिकम् अन्यत् किमपि कृष्णः इत्युक्ते तादृशमेव चित्रं स्फुरति धारावाहिनी मध्ये यत् कृष्णस्य चित्रम् आगतम् आसीत् तद्विना अन्यत् चित्रं न स्फुरत्येव इत्युक्ते किं जातम् अस्माकं या कल्पना शक्तिः आसीत् या च कल्पना एकैकस्य मनसि भिन्ना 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 आसीत् सा कल्पना इदानीं न्यूना अभवत् अत एव वदामि अस्माभिः नूतनं किञ्चित् स्रष्टव्यं चेत् कल्पनाः करणीयाः अतः जीवनम् इत्युक्ते जीविकानिमित्तं धनस्य सम्पादनं तत् केवलं न यथा अस्माकं शरीरस्य आहारः अपेक्षितः भवति तद्वद् मनसः अपि आहारः अपेक्षितः तादृशम् आहारम् एतादृशं साहित्यं ददाति यत्र कल्पना अधिका अस्ति ततः अग्रे आगच्छामः चेत् पञ्चतन्त्रं हितोपदेशः अनयोः विषयेपि बलदेवानन्दसागरमहोदयेन उल्लेखः कृतः एव पञ्चतन्त्रस्यापि एतावद् वैशिष्ट्यमस्ति जगतः अत्यन्तम् उत्कृष्टाः कथाः यत्र पशवः भाषन्ते मृगाः सम्भाषणं कुर्वन्ति कपीनां बुद्धिरस्ति चटकः चिन्तयति किमपि करोति सो एतादृश्यः कथाः पञ्चतन्त्रे सन्ति
तुम स्मरामि हम सर्वदा पे स्मारयितुम् इच्छामि पंचतंत्रम् इति कथन मात्रेण प्रायः संस्कृतज्ञाः वदन्ति पंचतंत्रम् किन्निमित्तम् अस्ति इति चेत् बालान् बोधयितुम् तो बालान् उद्दिश्य पंचतंत्र कथाः उक्ताः सन्ति एकया दृष्ट्या सत्यं चेदपि इदम् अस्माभिः ज्येष्ठैः न विस्मर्तव्यम् पञ्चतन्त्रस्यापि अनेकाः कथाः बालानां पुरतः वक्तुम् अयोग्याः ये पञ्चतन्त्रम् आन्तं प्रति कथं पठितवन्तः स्युः ते निश्चयेन एतद् अङ्गीकुर्युः मया यदा संक्षेप पञ्चतन्त्रम् इति किञ्चित् लेखितुम् आरब्धम् पञ्चतन्त्रस्य प्रत्येकं कथामपि स्वीकृत्य अनन्तरम् आधुनिक सरल भाषया तस्य निरूपणं कृतं तदा मम एतावान् विस्मयः जातः सर्वे वदन्ति पञ्चतन्त्र कथाः बालानां पुरतः वक्तुं योग्याः इति किन्तु पञ्चतन्त्रेपि प्रायः 40% अथवा 30% तु कथाः बालानां पुरतः वक्तुं अयोग्याः तेनाहं पञ्चतन्त्रस्य महत्त्वं न न्यूनीकरोमि कृपया अन्यथा न चिन्त्यताम् नीतिशास्त्रस्य बोधनम् एतत् पञ्चतन्त्रस्य प्रधानं लक्ष्यमस्ति नीतिशास्त्रस्य बोधनम् कस्मिन् प्रसङ्गे कीदृशं तद् बोधनम् आवश्यकम् तदर्थं तत्र तेन सर्वविधाः कथाः स्वीकृताः पञ्चतन्त्रस्य हितोपदेशस्य वा अथवा अनन्तरं मित्रवर्येण शुकसप्ततिः इति यस्य नाम सङ्कीर्तनं कृतम् एतेषां तु वैशिष्ट्यम् एतदस्ति अस्माकं प्राचीना या कल्पना आसीत् किञ्चित् काव्यमित्युक्ते तस्य काव्यस्य कश्चन उदात्तः नायकः भवेत् तादृशी या कल्पना आसीत् तां कल्पनाम् एताः कथाः भञ्जितवत्यः सामान्यः जनः कश्चन अपि कथायाः नायकः भवितुमर्हति कश्चन कुम्भकारः कश्चन तन्तुवायः कथायाः नायकः भवितुमर्हति इति पञ्चतन्त्रे दर्शितमस्ति हितोपदेशे दर्शितमस्ति शुकसप्ततिविषये किञ्चित् वक्तव्यं चेत् यथा मित्रवर्येण उक्तमेव अस्ति शुकः काञ्चित् उद्दिश्य कथां वदति प्रतिदिनं सा कथां वदति तस्याः पतिः प्रवासार्थं गतवान् भवति तस्य आगमनपर्यन्तम् एषा परपुरुषं प्रति यथा न गच्छेत् तथा निवारयितुं शुकः प्रतिरात्रम् एकां कथां वदति सा एव शुकसप्तति कथा अस्ति एतासु कथासु अपि अत्यन्तं वैशिष्ट्यमस्ति किन्तु एताः कथाः अपि सर्वाः अपि बालान् उद्दिश्य वक्तुं योग्याः न सन्ति चित्वा अस्माभिः वक्तव्याः सन्ति अतः यद्यपि कथनमस्ति पञ्चतन्त्रं हितोपदेशः शुकसप्ततिकथा इत्यादयः बालोपयोगिन्यः कथाः इति कथ्यन्ते तथापि अस्माभिः विचिन्त्य काः कथाः वक्तव्याः इति निर्णयः करणीयः पुनः विक्रमार्कचरितम् अथवा सिंहासनद्वात्रिंशिका वेतालपञ्चविंशतिः एतादृश्यः सर्वाः कथाः मूलतः कथासरित्सागरे सन्ति अतः कथासरित्सागरः इति यः अस्ति सः कथादृष्ट्या सागरः एव संशयः नास्ति भासस्य यानि अत्यन्तं प्रसिद्धानि नाटकानि सन्ति तेषां नाटकानाम् आकरग्रन्थः रामायणं वा महाभारतं वा कथासरित्सागरः वा ततः एव विषयं स्वीकृत्य सः भासः अपि कथाः रचितवान् अस्ति बाणभट्टः यां कादम्बरीं रचितवान् अस्ति तस्याः अपि मूलम् अत्रैव अस्ति अतः संस्कृतवाङ्मयम् अनन्तरकाले यद्यद् विकसितम् अभवत् तस्य सर्वस्यापि मूलम् एते ग्रन्थाः एव भवतु नाम आहत्य
इदमहम् अन्ते वक्तुम् इच्छामि एतादृश्यः कथाः याः सन्ति ताः अद्यापि प्रस्तुताः किमर्थम् इति चेत् बालानां न केवलं बालाः बालाः इत्येव वक्तव्यं नास्ति सर्वेषामपि अस्माकं कल्पनाशक्तिः वर्धनीया अस्ति यत्किञ्चित् कार्यं करणीयं चेत् नूतनं किञ्चित् करणीयं चेत् अस्माभिः प्रथमं तद्विषये कल्पना करणीया कल्पना करणीया चेत् अस्माकं कल्पनासामर्थ्यम् अधिकं भवेत् कल्पनासामर्थ्यम् अधिकं भवेत् चेत् कल्पना कथं करणीया तदर्थम् अस्माकं पुरतः किञ्चित् माडेल्स् आवश्यकानि विशिष्टाः कल्पना कथं कर्तुं शक्याः भूमौ तिष्ठन्तः वयं चन्द्रमण्डलपर्यन्तं गच्छेम सूर्यमण्डलपर्यन्तं गच्छेम तथा गन्तव्यं चेत् गन्तुं शक्यते इति प्रथमं कल्पनां करोतु अनन्तरं तद् शक्यते वा न वा इति पश्यामः कल्पनामेव न करोमि इति कल्पना दारिद्र्यं करोमि चेत् अस्माकं प्रगतिः भविष्यति किम् एतस्मात् कारणात् अस्माकं कल्पनाशक्तिः वर्धेत तदर्थम् अस्मिन्नपि काले एतादृशं साहित्यम् आवश्यकमेव अन्ते इदमेव वक्तुम् इच्छामि कथासाहित्यम् इति यदस्ति एतत् बाल्यकाले अस्माकं सर्वेषां कल्पनाशक्तिम् अवर्धयत् इतः परम् अग्रे अग्रिमवंशश्रेणी या अस्ति तासामपि कल्पनाशक्तिवर्धनम् अस्माभिः करणीयमस्ति अस्माकं बालाः एतद् भाग्यतः वञ्चिताः न भवेत् इदम् एकमेव वाक्यं वक्तुम् इच्छामि प्राचीनाः अस्माकम् अवस्थायां ये बाल्यं यापितवन्तः वयं स्मरेम अस्माकं मातरः अस्मान् आदाय कदाचित् गृहात् बहिरागत्य चन्द्रं दर्शयन्ति अस्मान् भोजयति स्म आकाशे विद्यमानं चन्द्रं दर्शयन्ति चन्द्रस्य कथां वदन्ति अस्मान् भोजयति स्म इदानीन्तन बालानां तद्भाग्यं नास्ति अहं सर्वदापि वदामि तथापि यद् शक्यं तद्वा अस्माभिः करणीयम् अनन्तरजाः ये सन्ति बालाः सन्ति तेषां कल्पना वर्धनम् अस्माकम् उत्तरदायित्वमस्ति तत् कर्तुं वयं यत्नरताः भवेम इति एतावत् निवेदयामि मम अत्र किञ्चित् कथयितुं ये अवसरं कल्पितवन्तः तेभ्यः सर्वेभ्यः अहं धन्यवादान् निवेदयामि मया उक्ते अंशे यदि ग्राह्यं किञ्चिदस्ति कृपया स्वीकुर्वन्तु दोषास्सन्ति चेत् क्षाम्यन्तु इति एतावदेव निवेदनं कृत्वा विरमामि महान् धन्यवादः श्रीमन् अत्यन्तं सन्तुष्टाः वयं भवतां मधुरभाषणेन अग्रे आशंसावचनानि वदति शङ्करनारायणमहोदयः शङ्करनारायणमहोदयः हायर् सेकेण्ड्री विभागे संस्कृत अध्यापकः अधुना गवर्नमेंट एडप्पल्ली हायर सेकेंडरी विद्यालये प्रिंसिपाल रूपेण दायित्वं वहति कविः अपि अस्ति स्वागतं महोदय ഹലോ ഈ പരിപാടിയിൽ പങ്കെടുത്തുകൊണ്ടിരിക്കുന്ന ഡോക്ടർ സരിത മഹേശ്വരൻ തായ്പള്ളി ഗവൺമെന്റ് എച്ച് ഒ ഡി വൈസ് പ്രിൻസിപ്പൽ ജയപ്രകാശ് സാർ ഡോക്ടർ കെ ജെ പൗലോ സാർ പ്രിൻസിപ്പൽ ഡോക്ടർ അമല വി കെ ഡോക്ടർ ബാല ദേവാനന്ദ് സാർ ഡോക്ടർ എച്ച് ആർ വിശ്വാസ്
डॉक्टर अजय मार्कर, शंकर नारायण सर, കോർഡിനേറ്റർ ഡോക്ടർ ഈശ്വരൻ സാർ, ഈ പരിപാടിയിൽ പങ്കെടുത്ത എല്ലാ വിശിഷ്ട വ്യക്തികൾക്കും എൻ്റെ പേരിലും കോളേജിൻ്റെ പേരിലും എസ് എഫ് ഐ യൂണിറ്റിൻ്റെ പേരിലും ആശംസ അറിയിക്കുന്നു. ഇതാനും ഛാത്രപ്രതിനിധി എവ ആശംസാം കൃതവാൻ അസ്തി. ശങ്കരനാരായണ മഹോദയ, शंकरनारायण महोदय सन्निहितः अस्ति. आरंभे आसीत् इदानीं. भवतु. तर्हि एतस्य उद्घाटनकार्यक्रमस्य अन्तिमकार्यक्रमः कृतज्ञताभाषणम् अस्ति. तद् यदा अस्माकं नोटिस् अनुसृत्य अजिकुमार् महोदयः अपि अत्र आशंसाभाषणार्थम् अस्ति, किन्तु स्वागतं तेन करणीयम् आपतितम् इति कारणेन तत्र तदन्तर्भूतम् इत्युक्त्वा कृतज्ञताभाषणं मयि कर्तव्यं, तद् इदानीं निर्वहामि. एतस्य कार्यक्रमस्य चिन्तनसन्दर्भतः अस्माभिः सह सर्वकार्येषु निरता आसीत् अस्माकं प्राचार्या अमला महाभागा. किन्तु अद्य अत्र ऑनलाइन माध्यमेन प्राप्तुं न शक्ता. तत्स्थानं वोढुं अत्यन्तं स्नेहेन आनन्देन सम्मतिं दत्तवान् अस्माकमेव संरक्षकसमिति अध्यक्षः कलामण्डलं पूर्वतन कुलपतिः उपकुलपतिः महोदयः डॉक्टर के जी पौलोस महाभाग. महाभागस्य कृते यावत् कार्तज्ञं वक्तव्यम् इति वयमपि न जानीमः. यद् वजसा कुर्मः तद् अपर्याप्तं, प्रवृत्त्या कुर्मः तद् कथम् इति अज्ञातम्. एवं सर्वदा तद्विषये अस्माकमेव परिभ्रमः अस्ति. तथापि सभायाः औपचारिकतां प्रगल्प्य पौलोस् महाभागाय तस्य दयायै स्नेहाय वयं कार्तज्ञं प्रकटयामः. तद्वद् अत्यन्तम् आनन्दस्य विषयः. अस्माकं मित्रवराः ज्येष्ठाः बलदेवानन्दसागर महाभागाः अत्यन्तसम्मर्दे अस्मिन् काले अपि अस्माभिः सह खण्डाद्वयं व्यापनं कर्तुम् अङ्गीकृतवन्तः महानुभावाः. बलदेवानन्दसागर महाभागाः यदा मया एतद् निवेदिता तदानीम् आनन्देन केरलराज्यस्य कार्यक्रमः इति कृत्वा, केरलप्रदेशस्य कार्यक्रमः इति कृत्वा अस्मासु स्नेहं प्रकटयन्तः अङ्गीकृतवन्तः. अत्र कार्यमात्रप्रसक्तम् अत्यन्तं गौरवतरं प्रभाषणमपि दत्तवन्तः. तेभ्यः महोदयेभ्यः संस्कृत महाविद्यालयस्य एतस्य नाम्नि कार्तज्ञं प्रकटयामः वयं, कृतज्ञाः वयं हे महानुभावा. ततोपि
अस्माकं आनन्दस्य विषयः कथा साहित्यं संस्कृतवाङ्मये इति विषयम् अधिकृत्य परीक्षित मेमोरियल लेक्चर परीक्षित स्मारक प्रभाषणं निर्वहन्तः अस्मान् तोषितवन्तः डॉक्टर एच आर विश्वास महाभागा संस्कृत भारत्याः अखिल भारतीय प्रशिक्षण प्रमुखा तदा देशे विदेशे च संस्कृत संभाषण आंदोलन निमित्तीकृत्य यात्रां कृत्वा पूर्ण समय संस्कृत सेवा निरताः संस्कृते संभाषण संदेशः इति यः अद्वितीयः मासपत्रिका विशेषः अस्ति तस्य संपादक कार्यं निरूढाः अस्मज्येष्ठाः तेभ्यः महोदयेभ्यः अपि संस्कृत कलालयस्य अस्य नाम्नि अस्माकं सर्वेषां कार्तज्ञं सप्रश्रयं प्रकटयामः धन्यवादाः श्रीमन्तः तथात्र समुपस्थिताः अस्माकमेव IQAC कोऑर्डिनेटर अजिकुमार महाभागाः प्रार्थनां कृतवती सरिता महाभागा तथा छात्रप्रतिनिधि रूपेण आशंसां दत्तवान् अमललाल शंकरनारायण महोदयः तथा एतेन सह प्रत्यक्षतया परोक्षतया कार्यं कृतवन्तः एतस्य सांकेतिकविद्यां कल्पितवन्तः तेषां सर्वेषां कृते कार्तज्ञं प्रकटयामि विशिष्य कृतज्ञतां वयं प्रकटयन्तः स्मः ये सदस्याः सन्ति केरलराज्यस्य प्रौढगंभीराः संस्कृतकुञ्जराः समुपस्थिताः डॉक्टर जी गंगाधर महोदय सदृशाः वल्सला महाभाग सदृश्याः मीनांबाल महाभाग स्वरूपाः चंद्रिका महाभागाः नडेश महोदयः आनंदराज महोदयः इत्यादयः केरलीय गण्यमान्याः संस्कृत विद्वांसः शताधिकाः अस्माकं एतस्मिन् कार्ये भागभाजः तेभ्यः सर्वेभ्यः संस्कृत कलालयस्य नाम्नि वयं कार्तज्ञं प्रकटयामः सर्वेषां पुनरपि कृतज्ञाः भवेम धन्यवादाः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 अग्रिम कार्यक्रमः प्रबन्धमण्डनम् अस्ति सार्धद्विवादने एव आरम्भः भवति तत्र अध्यक्षपादाः भवन्ति डॉक्टर जी गंगाधर नायर महाभागाः प्रबन्धावतरणं कुर्वन्ति डॉक्टर आनंदराज तथा डॉक्टर पी के शंकरनारायण महोदयः डॉक्टर अनिल कुमार एस डॉक्टर शारिका शशि डॉक्टर एन ए शिहाब इत्यादयः महाभागाः अत्यन्तं मनोहरं ज्ञानदायकं च विभागः भवति सपाद द्वादशवादने रंडे काल मणि समये लिंग उद्घाटितं भवति तदानीमेव सर्वे आरूढाः भवन्ति चेत् समय नष्टं विना कार्यं कर्तुं शक्नुमः चर्चामपि कर्तुं शक्नुमः अतः इदानीं एत कार्यक्रमस्य समापनं उद्घोषयितुं अध्यक्षपादान् पौलोस् महाभागान् उक्त्वा सर्वेषां कृते पुनः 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 कार्तज्ञं प्रकटीकृत्य विरमामि धन्यवादाः Los mismos pollos.
भवतु एषः कार्यक्रमः अत्र समाप्तः अग्रिमे सपाद द्विवादने वयं पुनः मिलामः।